Happy wedding day. शुक्लाम्बरधरं विष्णुं सदुत्तं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये वागीशात्य सुमनसः सर्वार्थानामुपक्रमे यत्यं नत्वा कृतकृत्य सुदं स नमामि जगजाननं श्री सरस्वती प्रार्थना सोद्युक्ता चतुर्भिः स्फटिकमणिमयी मक्षमालाधरां ददाना हस्तेनैकेन पद्मं सितमपि सह सुतं पुस्तकं चापरेण आशाकुण्डेन्दुसङ्गस्फटिकमणिनिभा पासमाना समाना सा मे देव देयं निवसतु वदने सर्वदा सुप्रसन्ना श्री वाल्मीकि स्तुतिः पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलं वाल्मीकिर्मुनिसिंहस्य कवितावनचारिण शृण्वन्तानादं को नयादि परां गतिं यः पिबन् सततं राम चरितामृतसागरम् अतृप्तं मुनिं वन्दे राचेत सर्वकल्मषम् श्री हनुमान श्रुति आंच अंजनानंदनं वीरं जानकी शोकनाशनं कपीशमक्षहन्तारं वन्दे लंका भयंकरम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीय विग्रहम् पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। श्रीरामध्यानम् वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदप्राचेतसा दासीत् साक्षात् रामायणात्मना वैदेही सहितं सूरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परम् व्याख्यान्तं भरतर्दिभिः परिवृतं रामं भजे श्यामलम्। श्री संक्षेप रामायणम् तपस्वाध्याय निरतं तपस्वी वाग्विदाम्बरम् नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम् कोऽन्वस्मिन् साम्प्रतल्लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्तः सर्वभूतेषु कोहितः विद्वान् कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् को जितक्रोधो द्युतिमान् को न सूयकः कस्य भिद्यति देवाश्च जातरोषस्य संयुगे एतदिच्छाम्यहं श्रोतुं परं कौतूहलं हि मे महर्षे त्वं समर्थोऽसि ज्ञातुमेवं विधं नरम्। श्रुत्वा चैतत्रिलोकज्ञो वाल्मीके नारदो वचः श्रूयतामिति चामन्त्र्य बृहृष्टो वाक्यमब्रवीत् बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहं भूत्वा तैर्युक्तः श्रूयतां नरः इक्ष्वागो वंशप्रभवो
रामो नाम जनैश्रुतः नियतात्मा महावीर्यो युतिमान् धृतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हनः विपुलांसो महाबाहुः कम्बग्रीवो महाहनुः महोरस्को महेश्वासो गूढजत्रूररिन्दमः आजानुबाहुः सुशिराः सुललाडः सुविक्रमः समसमविभक्ताङ्गः स्निग्धवर्णः प्रतापवान् पीनवक्षा विशालाक्षो लक्ष्मीवान् शुभलक्षणः धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्नः शुचिर्वश्यः समाधिमान् प्रजापतिसमः श्रीमान् धाता रिपुनिसूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षितां रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षितां वेदवेदाङ्गतत्त्वज्ञो धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुः अदीनात्मा विचक्षणः सर्वदाभिगतः सब्धिः समुद्र इव सिन्धुभिः आर्यः सर्वसमश्चैव सदैव प्रियदर्शनः स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्र इव गाम्भीर्ये धैर्येण हिमवानिव विष्णुना सदृशो वीर्ये सोमवत् प्रियदर्शनः कालाग्निसदृशक्रोधे क्षमया पृथिवी समः धनदेन समत्यागे सत्ये धर्म इवापरः तमेवं गुणसम्पन्नं रामः सत्यपराक्रमं ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथः सुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया यौवराज्येन संयोक्तुम् अच्छत्प्रीत्या महीपतिः तस्याभिषेकसम्भारान् दृष्ट्वा भार्यथा कैकेयी पूर्वं दत्तवरा देवी वरमेन मया चथा विवासनं च रामस्य भरतस्याभिषेचनं स सत्यवचनात् राजा धर्मपाशेन संयतः विवासयामास सुतं रामं दशरथः प्रियं स जगामवनं वीरः प्रतिज्ञामनुपालयन् पितुर्वचननिर्देशात् कैकेय्याः प्रियकारणा तं व्रजन्तं प्रियो भ्राता लक्ष्मणोऽनुजगामः स्नेहद्विनयसम्पन्नः सुमित्रानन्दवर्धनः प्रातरं दयितो भ्रातृ सौभद्रामनुदर्शयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमां वधूः सीताप्यनुगता रामं शशिनं रोहिणी यथा पौरेऽनुगतो दूरं पित्रा दशरथेन च शृङ्गिवेरपुरे सूतं गङ्गाकूले व्यसर्जयत् गुहामासाद्य धर्मात्मा निषादाधिपतं प्रियं गुहेन सहितो राम लक्ष्मणेन च सीतया ते वनेन वनं गत्वा नदीस्थिर्वा बहुदकाः चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यामावसतं कृत्वा रममाणा वने त्रयः देवगन्धर्वसङ्काशाः तत्र ते न्यवसन् सुखं चित्रकूटं गते रामे पुत्रशोकादुरस्तथा राजा दशरथः स्वर्गं जगाम विलभन् सुखं मृते तु तस्मिन् भरतो वसिष्ठप्रमुखैर्द्विजैः नियुज्यमानो राज्याय
नैचत्राज्यं महाफलः स जगाम वनं वीरो रामपादप्रसादगः कत्वादु स महात्मानं रामं सत्यपराक्रमम् अयाचत् प्रातरं रामम् आर्यभावपुरस्कृतः तमेव राजा धर्मज्ञ इति रामं वसौ ब्रवीत् रामो विवरमो परमोदारः सुमुखः सुमहायशाः न चैतत्पितुरादेशात् राज्यं रामो महाबलः पादुके शास्य राज्याय न्यासं तत्त्वा पुनः निवर्तयामास ततो भरदं भरदाग्रजः सकाममन पाप्यैव रामपादौ उपस्पृशन् नन्दिग्रामे करोत् राज्यं रामागमनं काङ्क्षया कवेषु भरते श्रीमान् सत्यसन्तोषिप्रियः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनमे क्रोध मनमेकाक्रो दण्डकान् प्रविवेशकः प्रविश्यतु महारण्यं रामो राजीवलोचनः विलादं राक्षसं हत्वा सर्वपङ्कं तद्ददर्शकः सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्य भ्रातरं तथा अगस्त्यवचनात् सैव जाग्रहेन्द्रं शरासनम् खड्गं च परमप्रीतस्तूनि साक्षय सायकौ वसतस्तस्य रामस्य वने वनचरैः सह ऋषयोऽभ्यागमन् सर्वे वधाय सुररक्षसां सदोषं प्रति शुश्राव राक्षसानां तथा वने प्रतिज्ञातश्च रामेण वधश्चयति रक्षसां ऋषीणामग्निकल्पानां दण्डकारण्यवासिनाम् येन तत्रैव वसता जनस्थाननिवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी ततः शूर्पणखा वाक्यात् उद्युक्तान् सर्वराक्षसान् खरं त्रिशिरसं चैव दूषणं चैव राक्षसं निजघानरणे रामः तेषां चैव पतानुगान् वने तस्मिन् निवसता जनस्थाननिवासिनां रक्षसां निहितान्यासन् सहस्राणि चतुर्दश ततो ज्ञातिवथं श्रुत्वा रावणः क्रोधमूर्छिता सहायं वरयामास मारीचं नाम राक्षसं वार्यमाणः सुबहुशो मारीचेन स रावणः न विरोधो बलवता क्षमो रावण तेन ते अनादृत्य तु तद्वाक्यं रावणः कालचोदितः जगाम सह मारीचः तस्याश्रमपदं तदा तेन मायाविना दूरं पवाह्य नृपात्मजौ जहार भार्यां रामस्य गृध्रं हत्वा जटायुषं गृध्रं च निहतं दृष्ट्वा कृतां श्रुत्वा च मैथिलीं राघवः शोकसन्तप्तो विललापकुलेन्द्रियः ततस्तेनैव शोकेन वृद्धं दग्ध्वा जटायुषं मार्गमाणो वने सीतां राक्षसं सन्ददर्शः कबन्धं नाम रूपेण कृतं घोरदर्शनम् तां निहत्य महाबाहु ददात सर्गदस्य च स चास्य कथयामास सबरिं धर्मचारिणीं श्रमणां धर्मनिपुणाम् अभिगच्छेति राघव सोऽप्यगच्छन् महातेजः
सबरिं शत्रुसूदनः सबर्या भूजितः सम्यक् रामो दशरथात्मजः पंपातीरे हनुमता संकथो वानरेणः हनुमद्वचनाच्चैव सुग्रीवेण समागतः सुग्रीवाय च तत्सर्वं संसद्रामो महाबलः आदितस्तद्यथावृतं सीतायाश्च विशेषतः सुग्रीवश्चापि तत्सर्वं श्रुत्वा रामस्य वानरः सकारा सख्यं रामेण प्रीतः सैवाग्निसाक्षिकं ततो वानरराजेन वैरानुकथनं प्रति रामया वेदितं सर्वं प्रणया दुःखितेन च प्रतिज्ञातं च रामेण तदा वालिवदं प्रति वालिनश्च बलं तत्र कथयामासा वानरः सुग्रीवः संगितः सासिन् नित्यं वीर्येण राघवे राघव प्रत्ययार्थं तु तुन्दुबेक्कायमुत्तमं दर्शयामास सुग्रीवो महापर्वतसन्निभं विस्मयित्वा महाबाहुः प्रक्षे शास्ति महाबलः पादां पुष्टेन शिक्षेव सम्पूर्णं दशयोजनम् बिभेद च पुनस्तालान् सप्तैकेन महेशुना गिरिं रसातलं चैव जनयन् प्रत्ययं तथा ततः प्रीतमनास्तेन विश्वस्तः स महाकपिः किष्किन्धां रामसहितो जगाम च गुहां तथा ततो गज्जत्तरिवरः सुग्रीवो हेमपिङ्गलः तेन नादेन महता निर्जगाम हरीश्वरः अनुमान्य तथा तारां सुग्रीवेण समागतः निजखान च तत्रैनं शरेणैकेन राघवः ततः सुग्रीववचनात् हत्वा वालिनमाहवे सुग्रीवमेव तत्राजे राघव प्रत्यपादयत् स च सर्वान् समानीय वानरान् वानरर्षभ दिश प्रस्थापयामास दिदृशूर्जनगात्मजाम् ततो कृत्रस्य वचनात् सम्पादेः हनुमान् बली तदयोजनविस्तीर्णं बप्लुवेलनार्णवं तत्र लङ्कां समासाद्यं पुरीं रावणपालितां रथर्ष सीतां ध्यायन्तीम् अशोकवनकामकात् गतां निवेदयित्वापि ज्ञानं प्रवृत्तिं विनिवेद्य च समाश्वास्य च वैदेहीं मर्दयामास तोरणम् पञ्चसेनाग्रहान् हत्वा अप्तमन्त्रीषुनानपि शनिष्भिष्य ग्रहणं समुभागमत् अस्य अस्त्रेणोन्मुक्तमात्मानं ज्ञात्वा पैतामहाद्वरात् मर्शयन् राक्षसान् वीरो यन्त्रिणस्तान् यदृच्छया ततो दग्ध्वा पुरीं लङ्कां मृते सीतां च मैथिलीं रामाय प्रियमाख्यातुं पुनरायान् महाकपिः सोऽभिगम्य महात्मानं कृत्वा रामं प्रदक्षिणं न्यवेदयदमेयात्मा दृष्ट्वा सीतेति तत्त्वतः ततः सुग्रीववहितो तीरं दतेः समुद्रं क्षोभयामास शैरैरादित्यसन्निभैः दर्शयामास चात्मानं समुद्रसरितां पतिः समुद्रवचनाश्चैव नलं सेतुमहारयत् तेन गत्वा पुरीं लङ्कां हत्वा रावणमाहवे रामः सीतामनुप्राप्य
परां प्रीतामुपागमते तामुवाच ततो रामः परुषं जनसंसति अमृष्यमाणा सा सीता विवेशज्वलनं शुचि ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्मषां बभौ रामः सम्प्रहष्टः पूजितः सर्वदैवतैः कर्मणा तेन महता त्रैलोक्यं सचराचरं सदेवस्य गणं तिष्ठन् राघवस्य महात्मनः अभिषिच्य लङ्कायां राक्षसेन्द्रं विभीषणं कृतकृत्यस्तथा रामः विह्वरः प्रमुमोदः देवताभ्यो प्राप्य समुद्राभ्य च वानर अयोध्यां प्रथितो रामः पुष्पकेन सुकृतौ वृतः भरद्वाजाश्रमं गत्वा रामः सत्यपराक्रमः भरतस्यान्तिके रामो हनुमन्तं विपर्धयते पुनराज्ञायिकां जलिपन् सुग्रीवसहितस्तदा पुष्पकं तत्समारोप्य नन्दिग्रामं ययौ तदा नन्दिग्रामे जटां दृष्ट्वा भ्रातृभिः सहितो नगः रामः सीतामनुप्राप्य राज्यं पुनरवाप्तवान् भ्रष्टो मुदितो लोकः दुष्टपुष्टः सुधार्मिकः निरामयोऽप्यरोगश्च दुर्भिक्षभयवर्धितः न पुत्रमरणं किञ्चित् द्रक्ष्यन्ति पुरुषाः क्वचित् नार्यश्च विधवा नित्यं भविष्यन्ति पतिव्रताः न चाग्निजं भयं किञ्चित् नाप्सु मज्जन्ति जन्तवः न वातजं भयं किञ्चित् नापि ज्वरकृतं तथा न चापि क्षुद्भयं तत्र न तस्करभयं तथा नगराणि च राष्ट्राणि धनधान्ययुतानि च नित्यं प्रमुदिता सर्वे यथा कृतयुगे तथा अश्वमेधशतैरिष्ट्वा तथा बहुसुवर्णकैः गत्वा कोट्ययुतं दत्त्वा ब्रह्मलोकं प्रयास्यति असङ्ख्येयं धनं दत्त्वा ब्राह्मणेभ्यो महायशाः राजवंशान् शतगुणान् स्थापयिष्यति राघवः चातुर्वर्ण्यं च लोकेऽस्मिन् स्वे स्वे धर्मे नियोष्यति दशवर्षसहस्राणि दशवर्षशतानि च रामो राज्यमुपासित्वा ब्रह्मलोक्यं ब्रह्मलोकं गमिष्यति इदं पवित्रं पावनं पुण्यं वेदैश्च संहितं यः पठेत् रामचरितं सर्वपापैः प्रमुच्यते एतदाख्यानमायुक्ष्यन् पठन् रामायणं नरः सपुत्रपौत्रः सगणः प्रेत्य स्वर्गे महीयते पठन् विजयो वा कृशः पद्ममीयात् स्यात् क्षत्रियो भूमिपतित्वमीयात् वणिक्जनः पण्यफलत्वमीयात् जनशूद्रोऽपि महत्वमीयात् इत्याख्ये श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये श्रीमद्बालकाण्डे श्रीरामायण कथा संक्षोभनाम प्रथम सर्गः समाप्तम्।
यस्य श्रीहनुमाननुग्रहबलात् तीर्णाम्बुधिर्लीलया लङ्कां प्राप्य निशाम्य रामदयितां भङ्क्त्वा वनं राक्षसान् रक्षादीपिनिहत्य वीक्षदशकम् दत्त्वा पुरीं तां पुनः जीर्णापि कपिभिर्युतोऽयम् यमनमस्तं रामचन्द्रं भजे। एकश्लोकी रामायण आतो राम तपोवनादिगमनं हत्वा काञ्चनं वैदेहीहरणं जटायुमरणं सुग्रीव सम्भाषणं निग्रहणं संस्कृतरणं लङ्कापुरी दहनं पश्चात् रावण कुम्भकर्ण निधनं एतत् रामायणम्। अलं कौसलेन्द्राय महनीय गुणात्मने चक्रवर्ती तनूजाय सार्वभौमाय मंगलम्। ओम सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै। ओम शांति शांति लोकाः समस्ताः सुखिनो भवन्तु।